ओम मुनित्रयं नमस्कृत्य तिरुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तत् सकृत् स्मरामः। तत्र समासान्त प्रत्ययानाम् इतोपि अग्रे अस्माभिः पठनं क्रियमाणम् अस्ति। तत्र टचः विधाय टच् इति समासान्तस्य विधायकानि सूत्राणि इतोपि अत्र तत्पुरुषसम्बद्धानि पठ्यमानानि सन्ति। तत्र ततः पूर्वम् अस्माभिः निषेधद्वयं न संख्यादेः समाहारे इति उत्तमैकाभ्यां च इति च पठितम्। ततः परम् अग्राख्यायामुरसः इति टच् प्रत्यय विधायकम् एकं सूत्रम् अपि च अनोष्मायः सरसां जातिसंज्ञयोः इति सूत्रान्तरं पठितम्। क्रमशः जातिपक्षे संज्ञापक्षे च उदाहरणानि दृष्टानि। तत्र अनोष्माय सरसोन्तानां टचः विधानस्य। अस्तु, इदानीं तस्मिन् एव सन्दर्भे नाम टचः एव सन्दर्भे समासान्त टचः एव सन्दर्भे वयम् अग्रिमं सूत्रं पश्यामः। तत्र सूत्रं भवति अग्रिमं ग्रामकौटाभ्यां च तक्षणः इति। ग्रामकौटाभ्याम् इत्यत्र ग्रामश्च कौटश्च ग्रामकौटौ ताभ्यां ग्रामकौटाभ्यां पंचमी विभक्तेः द्विवचनं भवति। च इति अव्ययपदम् अस्ति। तक्षणः इति पंचमी विभक्तेः तक्षन् इति शब्दस्य पंचमी विभक्तेः नपुंसकलिङ्गे नैव पुल्लिङ्गे पंचमी विभक्तेः एकवचनं भवति। टच अनुवर्तते, तत्पुरुषस्य इत्यनुवर्तते, समासान्ताः इत्यस्य अधिकारः अस्ति, तद्धिताः इत्यस्य, पुनश्च ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एते सर्वेपि अधिकाराः अत्र वर्तन्ते। तत्र सूत्रार्थः क्रियते आभ्याण्टजिति। यद्यपि मूले तु सूत्रार्थः नोक्तः तथापि व्याख्यात्रा उच्यते आभ्यां नाम ग्रामकौटाभ्यां परः यः तक्षन् शब्दः तदन्तात् तत्पुरुषात् टच् स्यात् इति अर्थः। एवं तर्हि सूत्रार्थः स्पष्टः। उदाहरणं पश्यामः। ग्रामतक्षः इति उदाहरणम्। तत्र ग्रामस्य तक्षः ग्रामतक्षः एवं रीत्या विग्रहः कर्तव्यः। ग्रामस्य तक्षाः इति प्रथमाविभक्तेः एकवचने तक्षाः इति। ग्रामस्य तक्षाः ग्रामतक्षः। ग्रामनस् तक्षन् सु समासः प्रायुसंज्ञा सुलुक् ग्रामतक्षन् इत्यवस्थायां ग्रामकौटाभ्यां च तक्षणः इत्यनेन सूत्रेण टच् इति प्रत्ययः समासान्तः। ग्रामतक्षन् आ इत्यवस्थायां नस्तद्धिते इत्यनेन अन् इति टि लोपः तदेव कथयति टचिटि लोपः। ग्रामतक्ष
ग्रामतक्षा अधुना अकारान्तत्वम् अस्य शब्दस्य सम्पद्यते। अतः ग्रामतक्षः इति रूपं सिद्ध्यति। अग्रे कथयति साधारण इत्यर्थः। नाम साधारणः सः तक्षाः, नाम तस्य अर्थस्पष्टतां कुर्वन् कथयति ग्रामे यावन्तः जनाः सन्ति तावतां विधेयः इत्यर्थः। नाम ग्रामे ये जनाः वर्तन्ते तेषां कार्यं पश्यति गत्वा, तेषां गृहे काष्ठादि सम्बद्धं कार्यं, निर्माणकार्यं, त्रोटन भग्नादिकार्यम् अथवा पुनर्निर्माणकार्यं सामान्येन यः पश्यति सः सामान्यः ग्रामस्य एषः तक्षाः। तस्य तर्हि तत्र समासान्तत्वेन अकारान्तत्वं तस्य शब्दस्य सम्पद्यते। ग्रामतक्षः इति वदामः। तक्षाश्च कः इति तदेव काष्ठादि विशेषस्य कार्यं यः करोति गृहनिर्माणादिषु। हिन्द्यां वयं बढ़ई इति वदामः। अस्माकम् उत्तरेषु तु हिन्द्यां मिस्त्री इति व्यवहारः अपि अस्ति। अस्तु, इति तु ग्रामपूर्वकात् तक्षन् शब्दात् टचः उदाहरणम्। इदानीं कौटपूर्वकात् तक्षन् शब्दात् टचः उदाहरणम् उच्यमानं वर्तते। तत्र आदौ कौट शब्दस्य अर्थविषये कथयति। किं कथयति? कुट्यां भवः कौटः इति। कुटी या भवति तस्यां यः भवः सः कौटः भवति। कुटी इति शब्दात् तत्र भवः इत्यस्मिन् अर्थे अण् प्रत्ययेन कौटः इति शब्दः निर्मितः भवति। कथयति अग्रे अर्थस्पष्टतां कुर्वन् व्याख्याता। कुटीम् एकां क्रयादिना सम्पाद्य तत्र यो वसति, नाम कुटीं क्रयणं कृत्वा कुटीं सम्पाद्य, नाम कुट्याः निर्माणं कृत्वा वा अथवा स्वीकृत्य तत्र यः वसति, न तु परकीयभूमिप्रदेशे सः कौटः इत्यर्थः। नाम स्वकीयायां कुट्यामेव तत्र कार्यं करोति जनानां। तद् वयम् आधुनिके अस्मिन् व्यवहारे अपि द्रष्टुं शक्नुमः। केचन जनाः ते तद् विशेषसम्बद्धाः, नाम यः तक्षाः भवति नगरेषु वा ग्रामेषु वा, एकः तु भवति सः स्वयं गृहम् आगत्य कार्यं करोति, अपरः भवति सः सम्यक्तया एकत्र आपणं कृत्वा तत्रैव कार्यं करोति। तस्य कृते तत्रैव आर्डर् आगच्छति, सः तत्रैव आन्लैन् आर्डर् आगच्छति वा अथवा जनः तत्रैव आगत्य निर्दिशति मम कृते एतद् वस्तु काष्ठस्य निर्मातु अथवा किमपि अन्यत्। सः बहिः न गच्छति, सः तत्रैव तिष्ठति। नाम परकीयभूमिप्रदेशे न तिष्ठति, स्वकीयायां कुट्यामेव तिष्ठति। अतः सः कौटः भवति। तादृशकौटशब्दपूर्वकात् तक्षन् शब्दात् टच् भवति। पुनः तत्र अर्थस्फोरणं कुर्वन् कथयति फलितमाह स्वतन्त्रः इति। नाम सः स्वतन्त्रः अस्ति, तेन अपरेषां गृहाणि गत्वा तत्र कार्यं कर्तव्यम् इति नास्ति। स्वयं स्वेच्छया तत्र स्वीयायां कुट्यां स्थित्वा कार्यं करोति इत्यर्थः। कौटतक्षः इति। स चासौ तक्षाश्च। भवति स चासौ तक्षा च। तक्षा प्रथमा एकवचने तक्षाः इति वा तक्षा इति वा तक्षा इति स्यात्। मया पूर्वं तक्षाः इत्युक्तं किल, तत्तु न युज्येत। यतः विसर्गः कुतः आगतः। तर्हि तत्र स चासौ
तक्षाश्च इति न भवेत्। तक्षा प्रथमा विभक्तेः एकवचने तक्षा विसर्गरहितं रूपम्। विसर्गरहितमेव रूपम् अस्ति। अतः यथा शर्मन् इत्यस्य शर्मा इति भवति खलु पुल्लिङ्गे, तद्वत् तक्षन् इत्यस्य तक्षा, शर्मा शर्माणो शर्माणः, तक्षा तक्षाणो तक्षाणः इति एवं रीत्या रूपाणि अत्र अवगन्तव्यानि। भवतु। तर्हि कौटुतक्षः इत्यपि रूपं सिद्ध्यति, यथा ग्रामतक्षः इति साधितं। प्रक्रियायां नास्ति भेदः, अयमेव भेदः। ग्रामतक्षः इत्यत्र ग्रामपूर्वपदत्वं, प्रकृते तु कौट इति पूर्वपदत्वं भवति। एवञ्च एतावान् विचारः अस्मिन् सूत्रे वर्तते। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं वर्तते, टच् प्रत्ययविधायकमेव सूत्रं वर्तते, अतेष्वमः इति। तत्र अतेः इति अति इति शब्दस्य पञ्चमी विभक्तेः एकवचनं भवति। शुनः इति श्वन् इति नकारान्तस्य शब्दस्य पञ्चमी विभक्तेः एकवचनं भवति। टच् तत्पुरुषस्य समासान्ताः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वम् अनुवृत्त्यधिकारादिवशात् लभ्यते। अस्तु। सूत्रार्थः मूलेनोक्तः स्पष्टत्वात्, परन्तु व्याख्याता कथयन् अस्ति। किम्? अति इति अव्ययात् परः यः श्वन् शब्दः तदन्तात् तत्पुरुषात् टचित्यर्थः इति। उदाहरणं निर्मीयते। अतिश्व इति। अतिश्वो वराहः इति। कथं विग्रहः? श्वानम् अतिक्रान्तः इति विग्रहः। तर्हि तत्र श्वन् अम् अति इति अलौकिकविग्रहे सति अत्यादयः क्रान्ताद्यर्थे द्वितीयया इत्यनेन सूत्रेण वार्तिकेन समासः। अतः अतिश्वन् इत्यवस्थायां तत्पुरुषः अयम्, अतः तत्पुरुषान्तात् टच् केन अतेष्वमः इत्यनेन। टिलोपः नस्तद्धिते इत्यनेन टिलोपः। अतिश्वन् अतिश्व अतिश्वः सुसस्य ऋत्विसर्गे अतिश्वः इति सिद्ध्यति। कथयति श्वापेक्षयाधिकवेगवान् वराहः इत्यर्थः। उदाहरणं दत्तं खलु, अतिश्वः वराहः। अतिश्वः कः? वराहः। नाम यथा यावता वेगेन श्वा धावति ततोपि अधिकः वेगः अस्य अस्ति वराहस्य, अतः अयम् अतिश्वः वर्तते। अतिश्व इति शब्दः अकारान्तत्वेन लभ्यते अस्माकं सविधे समासान्तप्रत्ययद्वारा। श्वन् शब्दस्तु स्वतन्त्रः नकारान्तः अस्ति इति वयं जानीमः। श्वा श्वानौ श्वानः। तक्षन् इत्यत्र वितक्षा तक्षाणौ तक्षाणः। तक्षा तक्षाणौ तक्षाणः वा तक्षा तक्षणौ तक्षणः। प्रक्रिया एकवारं तत्र अवलोकनीया शब्दाधिकारे। अस्तु, भवतु। श्वाश्वानौ श्वानः इति तु निश्चप्रचम्। तक्षन् शब्दस्य रूपाणि अपि तथैव स्युः इति भावयामि। भवतु। ततः स्त्रियाम् अपि एकम् उदाहरणं दत्तवान्। किम्? अतिश्वी सेवेति। कः अर्थः उच्यते? श्वानम् अतिक्रान्ता इत्यर्थः। का सा सेवा?
तर्हि प्रकृते अर्थं कथयति किं श्वापेक्षया नीचा सेवा इति यावत् नाम श्वसेवा यथा भवति तदपेक्षापि अधस्तरं भजते एषा सेवा इति वा इत्यर्थः ग्राह्यः। तर्हि नाम श्वा यथा सेवां करोति स्वामिनः ततोपि निकृष्टा इयं सेवा इत्यर्थः विवक्षितः स्यात्। तर्हि तदेव अतिश्वन् इत्यत्र पूर्वत् समासः टच टिलोपः अतिश्व इति आयाति। टचः टित्वम् इति कृत्वा टिड्ढाणयद्वय सजलग्नहि मात्र चितैव ठक्टङ्कं कुरपः इत्यनेन ङीप् यस्येति च इत्यनेन अतिश्व इत्यत्र वकारोत्तरवर्ति अकारलोपः। अतिश्वी पुनः सु हल्यादिना तस्य लोपः अतिश्वी इति रूपं सिद्धं भवति। तर्हि कथं क्व प्रयोगः कर्तुं शक्यते? यदि तादृशीं कश्चन सेवां करोति या सेवा नाम श्वापेक्षयापि निकृष्टा भवति इति तमर्थं बुद्धौ संस्थाप्य अन्यत्र प्रयोगः कर्तुं शक्यते। विशिष्य काव्यप्रयोगाः एतादृशसन्दर्भेषु अवलोकयितुं शक्यन्ते। पाणिनीयसूत्राणां विषये काव्यप्रयोगः यदि द्रष्टव्यः तर्हि रावणार्जुनीयम् इति काव्यं यत् अष्टाध्यायीसूत्रक्रमम् अनुसृत्य सूत्रस्य अष्टाध्यायीसूत्रोदाहरणानि मनसि कृत्य यत् काव्यं निर्मितं वर्तते तत् काव्यं पठितुं शक्यते। इतोपि उदाहरणानां पूर्णतया स्पष्टता जायते भवतु। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं टच विधायकं सूत्रं प्रविशामः। तत्र सूत्रं वर्तते उपमानादप्राणिषु इति। तत्र उपमानात् इति पंचमी विभक्तेः एकवचनम्, अप्राणिषु इति सप्तमी विभक्तेः एकवचनम्। अधिकाराः अनुवृत्तयश्च पूर्ववदेव वर्तन्ते। सूत्रार्थः उक्तः। अप्राणि विषयक उपमानवाचिनः शुनष्टत् स्यात् इति। नाम उपमानवाची यः श्वन् शब्दः सः शब्दः यदा अप्राणिषु उपयुज्यते। कथं श्वन् शब्दः अप्राणिषु तस्य प्रयोगः भवति, अप्राणिवाचकत्वं कथं भवति इति तु उदाहरणं दृष्ट्वा ज्ञास्यते। उपमानशब्दः न तु साक्षात् श्वन् इति तस्य श्वत्वम् आदाय नाम अथवा तदेव शुनः सजीवत्वम् आदाय तत्र प्रवर्तते। उपमानत्वपक्षे तु अप्राणिवाचकत्वं तस्य भवितुम् अर्हति। तर्हि तदन्तात् नाम तादृश उपमानवाचकान्तात् श्वन् इति शब्दान्तात् तत्पुरुषात् टच प्रत्ययः भवति इत्यर्थः। तत्र उदाहरणेन इतोपि विषयः स्पष्टनाय यास्यति। उदाहरणं दातव्यं वर्तते, अतः उदाहरणाय अपेक्षितस्य पदस्य अर्थः वक्ष्यते। उदाहरणं दत्तम् आकर्षः, आकर्षः श्वा इव, आकर्षश्वः इति उदाहरणं। तस्य लौकिकविग्रहः कथम् आकर्षः श्वा इव, आकर्षश्वः इति। तर्हि कथम् अत्र आदौ उदाहरणस्य सिद्धिं पश्यामः, अनन्तरम् अर्थकरणमपि भविष्यति। आकर्ष इति शब्दात् श्वन् इति शब्दात् परे यः श्वन् शब्दः तस्मात् टच् प्रत्ययः। तर्हि आकर्ष श्व
पूर्ववत् टिलोपादिकं सर्वं भूत्वा सर्वं कृत्वा वयम् आकर्षस्वः इति प्रयोगं प्राप्नुमः। तत्र आकर्षः नाम कः इति स्पष्टता यदि जायते तर्हि कथं श्वन् शब्दः प्रकृते उपमानवाचकः वर्तते इत्यस्यापि स्पष्टता भविष्यति। तदर्थं कथयति किम् आकृष्यते कुसूलादिगतधान्यम् अनेन इत्याकर्षः। नाम कुसूलं नाम तदेव खलपूः, खलियान् इति हिन्द्यां वदामः खलु। तद् आकर्ष्यते, तद् आकृष्यते। तत्र कुसूलादिषु यद्धान्यं येन सः आकर्षः भवति, तस्य आकृतिः अग्रे कथयति पञ्चाङ्गुलो दारुविशेषः। नाम तादृशः दारुविशेषः अस्ति, सः तादृश काष्ठविशेषः निर्मितः भवति यत्र पञ्च अङ्गुलयः इव भवन्ति। तासाञ्च तत्र विद्यमानानां पञ्चाङ्गुलीनाम् आकृतिः तथा भवति यथा शुनः पञ्चाङ्गुलीनाम् आकृतिः भवति। अतः तेन शुना सह प्रकृते उपमानत्वं क्रियते। शुनः साक्षात् शुना सह अपि न, शुनः यत् अङ्गुल्यः भवन्ति इति, तस्य पंजरम यथा भवति वयं वदामः खलु हिन्द्याम्, उसके पंजे की तरह इसकी आकृति है। अतः तस्य पंजरः इव तस्य पंच अंगुल्यः यथा याः भवन्ति तद्वत् आकृतिः यस्य अस्ति सः उच्यते आकर्षः। अतएव प्रकृते तस्य आकृतिः शुना सह साम्यं भजते। अतः श्वन् शब्दः प्रकृते उपमानवाचकः भवति। परन्तु कस्य उपमानवाचकः? अप्राणिवाचकस्य। अप्राणिवाचकः कः? आकर्षः इति वर्तते। तदा एव टच नान्यथा। तर्हि प्रकृते अस्माभिः तत्पुरुषप्रकरणे समासः पठितः, समासविधानं पठितम् उपमिदं व्याघ्रादिभिः सामान्या प्रयोगे इति। तेन सूत्रेण प्रकृते समासः भवति आकर्षश्वन् इत्यस्मात् टच टिलोपः पूर्ववत् सर्वाणि कार्याणि आकर्षश्व इति रूपं भवति। अतः आकर्षश्वः इति अकारान्तत्वेन इदं पदं लभ्यते। प्रत्युदाहरति कः? व्याख्याता। एकं प्रत्युदाहरणं ग्रन्थकारेण प्रदत्तं वर्तते, एकं प्रत्युदाहरणं व्याख्यात्रा चिन्त्यमानं वर्तते। किम्? उपमानात् किम् इति पृच्छति। नाम उपमानवाचकत्वं यत्र शुनः नास्ति तत्र समासान्तः टच् न भवति इत्यर्थः। शुनः निष्क्रान्तः निश्वा इति। नाम शुनः अतिक्रमणं कृत्वा यः गतः सः निश्वा। सः यः कोऽपि भवितुमर्हति, वराहोऽपि भवितुमर्हति, अथवा कश्चन वन्यः श्वा वर्तते, तस्य मारणाय कश्चन धावितः, अतः बाणं त्यक्तवान् पृष्ठभागात्। सः बाणः शुनी तु न प्रविष्टः, परन्तु शुनम् अतिक्रान्त्य तस्य सकाशादेव अग्रे निर्गतः। अतः तादृशप्रसङ्गेषु निश्वा बाणः इति वक्तुं शक्यते, अथवा निश्वा वराहः इति वा वक्तुं शक्यते। अथवा कदाचित् तस्य उदरच्छेदं कृत्वा तस्मात् अग्रे एव निर्गतः बाणः, तादृशोऽपि नाम तथात्वेन अतिक्रमणं कृत्वा निर्गतः बाणः अपि निश्वा भवितुम् अर्हति। अथवा प्रसङ्गान्तरे कथञ्चिदपि यत्र अर्थसङ्गतिः भवितुम् अर्हति। एतत्तु उपमानात् इति न उच्येत यदि सूत्रे, तर्हि
श्वः निश्वा इत्यत्रापि समासान्तः टच् स्यात् तन्मा भूत् इति उपमानात् इत्युच्यते इति व्याख्यात्रा उक्तम्। अन्यत् प्रत्युदाहरण मूले ग्रन्थकारेण उच्यते अप्राणिषु किम् वानरः श्वा इव वानरश्वा नाम श्वन् शब्दः उपमानत्वं भजेत कस्य अप्राणिन एव कस्यचित् प्राणिनः भजते यदि तर्हि तु समासान्तः न यथा वानरः श्वा इव अयं वानरः यः अस्ति सः श्वा इव वर्तते अत्र श्वन् यद् उपमानत्वं भजते यस्य उपमानत्वं भजते सः अस्ति वानरः स तु अप्राणित्वं न भजते वानरे तु प्राणाः भवन्ति अतः कृत्वा प्रकृते समासान्तप्रत्ययः अपि न भवति अतः यथा श्वन् इति शब्दस्य प्रथमा विभक्तेः एकवचने श्वा इति प्रयोगः भवति तद्वत् प्रकृते वानर इति उपमानवाचिना सह श्वा इत्यस्य श्वन् इत्यस्य समासे सति वानरश्वा इत्येव तत्रापि अन्ते श्वा इति श्रूयते यदि तु अप्राणिषु इति न कथ्येत उपमानात् इत्येव यदि उच्येत तर्हि तु प्रकृते अपि समासान्तः टच् स्यात् वानरश्वः इति अनिष्टप्रयोगः स्यात् तन्मा भूत् एतदर्थम् अप्राणिषु इति उच्यते। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अधुना वयं टचः प्रसङ्गे अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते उत्तरमृगपूर्वाच्च सक्थ्नः इति। प्रकृते मोतीलाल बनारसीदास इति प्रकाशने सक्थः इति पाठः दृश्यते सः अपपाठः सक्थ्नः इत्येव पाठः तत्र कर्तव्यः यतः सक्थि इति शब्दस्य पञ्चमी विभक्तेः एकवचनं तत्र विवक्षितं तत्र च सक्थ्नः इत्येव प्रयोगः भवति अतः सः अस्मिन् प्रकाशने एषः दोषः वारणीयः यदि श्रोतॄणां भवतां हस्ते तत्प्रकाशनम् अस्ति तर्हि भवतु। उत्तरमृगपूर्वात् पञ्चमी विभक्तेः एकवचनम् अस्ति उत्तरञ्च मृगश्च उत्तरमृगौ पूर्वं यस्य तत् उत्तरमृगपूर्वं तस्मात् उत्तरमृगपूर्वात् इति वा अथवा उत्तरमृगपूर्व इत्यपि शब्दः तत्र विवक्षितः सत्यं तथा नास्ति उत्तरमृगपूर्वात् इति नास्ति अत्र समाहारद्वन्द्वः एव अस्ति पूर्वशब्दः अपि अपेक्षितः अतः कथं विग्रहः कर्तव्यः उत्तरञ्च मृगश्च पूर्वञ्च उत्तरमृगपूर्वं समाहारद्वन्द्वः तस्मात् उत्तरमृगपूर्वात् इति कसूत्रार्थः इति चेत् तदेव कथयति उत्तरमृगपूर्व एभ्यः उपमानाच्च परः यः सक्थिशब्दः तदन्तात् तत्पुरुषात् तत् स्यात् इत्यर्थः सूत्रे च ग्रहणमिति कृतं तच्च ग्रहणसामर्थ्यात् गतसूत्रात् नाम उपमानादप्राणिषु इत्यस्मात् उपमानात् इत्यपि आयाति अतः उत्तरमृगपूर्व क्रमशः एते तु पूर्वम् अपेक्षिताः कस्मात् शब्दात् सक्थिशब्दात् तदा टच् भवति अपि च उपमानवाचकः शब्दः अपि यदा सक्थिशब्दात् पूर्वं भवति तादृशसख्यन्तात् अपि टच् प्रत्ययः भवति इति आहत्य सूत्रार्थः ज्ञायते क्रमशः उदाहरणानि द्रष्टव्यानि तत्र प्रथमम् उदाहरणम् उत्तरसक्थम् इति सक्थि नाम जघनदेशः इति अस्माभिः ज्ञायते एव जङ्घा तत्र उत्तरं सक्थि
उत्तरं चैतत् सक्थि च इति विग्रहः क्रियते। तादृशविग्रहे तत्र उत्तर इति पूर्वकात् सक्थिशब्दात् टच् प्रत्ययः, टच् सति भत्वात् इलोपः। उत्तर सक्थ इति रूपम् अवशिष्यते। उत्तरसक्थ एतस्मात् सुप्रत्ययः सोः तत्र अम् पूर्वरूपादिकं कृत्वा उत्तरसक्थम् इति भवति। नाम सक्थि यद्वर्तते तस्य उत्तरभागः यः भवति तस्य कृते उच्यते इदं मम शरीरस्य उत्तरसक्थं वर्तते इति। ततः परम् ततः परं मृग इति अग्रे किमपि कथयति व्याख्याता। पूर्वं सक्थि इति विग्रहे पूर्वकालैक इति समासः। एषः व्याख्याता साक्षात् पूर्वशब्दस्य व्याख्याने गतः। ततः पूर्वं मृगशब्दविषये उदाहरणं यदस्ति तदपि द्रष्टव्यं, तद् व्याख्यायां नास्ति, तदस्माभिः द्रष्टव्यम्। किमुदाहरणं दत्तं? मृगसक्थम्। कथं तत्र तत्पुरुषः इति चेत् मृगस्य सक्थि मृगसक्थम्। तत्र समासान्तः टच् प्रत्ययः, मृगः च पशुविशेषः भवति इति वयं जानीमः। अतः मृगसक्थम् इति प्रयोगः पूर्ववत्। ततश्च अग्रे शब्दः तत्र वर्तते पूर्वशब्दः। अतः पूर्वशब्दस्य उदाहरणस्य विषये तु व्याख्यात्रा कथितं किं पूर्वं सक्थि इति विग्रहे। उत्तरसक्थम् इत्यत्र समासः केन ज्ञातव्यः? विशेषणं विशेषेण बहुलम्। पूर्वसक्थम् इत्यत्र समासः केन? पूर्वकालैकसर्वजरत्पुराणनवकेवला समानाधिकरणेन इत्यनेन सूत्रेण समासः तत्र भवति। तदेव उक्तमपि खलु, पूर्वसक्थि इति विग्रहे पूर्वकालैकसर्वजरत् इत्यनेन समासः। परन्तु पूर्वकालैकसर्वजरत् इत्यत्र अस्माभिः समासस्य पूर्वकालसन्दर्भे उदाहरणं किं दृष्टमासीत्? स्नातानुलिप्तः इति अहं चिन्तयामि। एकवारं द्रष्टव्यम्, एतेन समासः युज्यते वा न वा इति चिन्तनीयम्। यद् व्याख्याता उक्तम् पूर्वकालैकसर्वजरत्पुराणनवकेवलाः तत्पुरुषसमासे एव इदं सूत्रं पठितम्। पूर्वकालैकसर्वजरत् 65तमे पृष्ठे इदं सूत्रं वर्तते। तत्र पश्यामश्चेत् विशेषणं विशेषेण इत्येव सिद्धे पूर्वनिपातनियमार्थं सूत्रम् एकशब्दस्य दिक्शब्दे संज्ञायाम् इति नियमबाधनार्थं च। यस् उदाहरणमस्ति पूर्वं स्नातः पश्चादनुलिप्तः, स्नातानुलिप्तः एवं खलु। तर्हि पूर्वकाल इत्यनेन कथं समासः? पूर्वकालवृत्तिरित्यर्थः। पूर्वं कालः यस्य सः पूर्वकालः। तादृशी वृत्तिः तु अत्र तु नास्ति खलु कुत्र? पूर्वसक्थम् इत्यत्र। अतः पूर्वकालैकसर्वजरत् पुराणकेवलाः इत्यनेन अत्र समासः न भवेत्।
अतः सूत्रकारेण यदुक्तं पूर्वकाल इति समासः तत्तु न युज्येत। पूर्वं चैतत् सक्थि च इति यदि विग्रहः क्रियेत तर्हि तु प्रकृतविशेषणसमासः एव खलु वक्तव्यः। अथवा सक्थ्नः पूर्वम् इति वा उच्येत पूर्वं कार्यस्य, तर्हि एकदेशीसमासः वा वक्तव्यः। कथं पूर्वकालैकसर्वजरत्पुराण नाम अत्र पूर्वं स्नातः पश्चात् अनुलिप्तः इत्यादिवत्, स्नातानुलिप्तः इत्यादिवत् तादृश प्रसङ्गः नास्ति खलु अत्र। अतः तेन समासः न युज्यते इति मे भाति। अस्तु, एकां टीकां पश्यामि, तेन किमुक्तम् इति। अनादप्राणिषु उत्तरमृगपूर्वाच्च सक्नः उत्तरसक्थम् मृगसक्थम् एषोऽपि तथैव वदति पूर्वकालैक्। पूर्वकालैक् इत्यनेन समासः इत्येव उच्यते एतेनापि। यतः तत्र पूर्व इति शब्दः न विवक्षितः खलु केन, पूर्वकालैक इत्यनेन। तत्र तु पूर्वकाल इत्यनेन नाम पूर्वकालवृत्तिः यः वर्तते तस्य उत्तरकालवृत्तिना समासः भवति। यथा पूर्वं स्नातः पश्चादनुलिप्तः, तत्र पूर्वं कः, पूर्वं स्नातः ततः अनुलिप्तः, स्नात अनुलिप्त इत्यनयोः समासः भवति, न तु पूर्वशब्दस्य समासः भवति। पूर्वकालः समस्यते, अत एव तत्र स्नातानुलिप्तः इति उदाह्रियते। अतः पूर्वकालैकसर्वजरत्वेन समासः न युज्यते अत्र। अतः व्याख्यात्रा इदम् असङ्गतम् उक्तम् इति वक्तुं शक्यते इति पठितं स्मृतम्। अतः अयं विषयः गृहीतः अभूत्। परन्तु अन्येऽपि टीकाकाराः धैर्यपूर्वकं तत्र एवं लिखन्तः सन्ति। किमपि कश्चन विशेषः स्यात् वा, एकवारं नागेशं पश्यामि। पूर्वकालैकसर्वजरत् इत्यत्र पूर्व इत्यनेन पूर्वशब्दोऽपि गृह्येत वा इति तथा न स्यात्। यद्यपि अत्र विशेषः एव नास्ति, अतः नागेशः किमपि न वदेत् इति भाति। तथापि एकवारं शेखरः द्रष्टव्यः। उत्तरमृगपूर्वात् सक्नः फलसक्थमिति मयूरव्यञ्जकादित्वात् समासः। अस्तु, अत्र तु उक्तवान् एषः फलसक्थ इति इत्यत्र समासविषये उक्तवान्। परन्तु पूर्वकाल इत्यत्र पूर्वकालिक इत्यनेन समासः न युज्यते भोः। अस्तु अस्तु अस्तु, भवतु। तर्हि इदं परिष्करणीयं, नूनमेव परिष्करणीयम्, अन्यथा तद् दोषाय भवति। अहम् एकक्षणं फुट्नोट् कृत्वा मम मदीयग्रन्थे अपि लिखामि। इदं तु न युज्यते विशेषणसमासः अथवा एकदेशीसमासः वा वक्तव्यः। भवतु। पूर्वकाल सर्वजरत्पुराण न केवल पूर्वकालैक सर्वजरत्पुराण केवलः इति समानाधिकरणेन इति खलु सूत्रम्। अतः न सम्भवति। भवतु। इदानीं च ग्रहणसामर्थ्यात्
उपमानात् इति पदं यद् लब्धं तद् सम्बद्धम् उदाहरणं किं फलकसक्थम् इति। तत्र फलकम् इति उपमा फलकम् इति यदस्ति तद् उपमानवाचकत्वं भजते, एवं किल। तत्र फलकम् इव सक्थि इति विग्रहः क्रियते। अतः फलक सुसक्थिसु इति अलौकिक विग्रह वाक्यं। तत्र समासः मयूरव्यंजकादित्वात् साधनीयः। फलकमिव सक्थि इति विग्रहे मयूरव्यंजकादित्वात् समासः। मयूरव्यंजकादयश्च इति सूत्रं वयं पठितवन्तः स्मः। तत्र महान् विचारः कृतः आसीत्। कथयति सर्वत्र टच नाम एतेषु सर्वेषु उदाहरणेषु उत्तरमृगपूर्व एतेभ्यः शब्देभ्यः परे सक्थि शब्दः यदा भवति तत्रापि टच अस्माभिः कृत एव, अत्रापि तद्वदेव टच तिलोपः नाम सक्थि इत्यत्र विद्यमानस्य इकारस्य लोपः इत्यनेन भत्वात् टिरूपस्य इकारस्य लोपः इत्यर्थः। केन यस्येति चैत्यनेन खलु। अतः फलकसक्थसु अं पूर्वरूपादिकं विधाय फलकसक्थम् इति रूपं सिद्ध्यति इत्यर्थः। नाम सक्थि यद्वर्तते तत् फलकम् इव वर्तते। फलकम् इत्यस्य अर्थः तत्र वयं बहुषु अर्थेषु फलकशब्दस्य प्रयोगं कुर्मः। यथा श्यामफलकं, कृष्णफलकम् इति। अथवा फलकं नाम हिन्द्यां कथयामश्चेत् पटरी इत्यपि कथ्यते। सन्दर्भानुसारं तस्य तत्र उपमानत्वं प्रदातुं शक्यते। भवतु। एवञ्च एतत् सूत्रगतः विशेषः समाप्तः भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। टच विधायकमेव सूत्रमस्ति नावो द्विगोः इति। सूत्रे पदच्छेदं पश्यामः यदि नावः इति पंचमी विभक्तेः एकवचनम् अस्ति। द्विगोः इति द्विगुशब्दस्य पंचमी विभक्तेः एकवचनम् अस्ति। नावः इति पंचम्यन्ते तु शब्दः मूलशब्दः भवति नौ इति। नौ इति औकारान्तः शब्दः भवति। आम्, उदाहरणं द्रष्टव्यम्। सूत्रार्थः उक्तः मूले नौ शब्दान्ताद् द्विगोष्टक् स्यात्। नाम तादृशः द्विगुः यः नौ शब्दान्तः भवति तादृशात् टच् भवति। न तु तद्धितलुकी इत्युक्तं खलु। नाम तद्धितलुकी सति न, यत्र तद्धितप्रत्ययः आगतः तस्य लुक् जायते तत्र न कुतः अयमर्थः स्वीक्रियते चेत् कथयति घोरतद्धितलुकी इत्यतः मण्डूकप्लुत्या तदनुवृत्तेरिति भावः। केभ्यश्चित् सूत्रेभ्यः पूर्वं घोरतद्धितलुकी इति सूत्रं पठ्यते। ततः अतद्धितलुकी इत्यस्य तत्र अनुवर्तनं भवति इत्यर्थः। मण्डूकप्लुत गतिन्यायेन। मण्डूकप्लुतिश्च अस्माभिः अनुवृत्तिक्रमे बहुधा पूर्वं चर्चितः वर्तते। अस्तु, किमुदाहरणं? द्विनावरूप्यः इति। द्वाभ्यां नौभ्याम् आगतः द्विनावरूप्यः इति। तत्र तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासः भवति। विग्रहः कथं? द्वाभ्यां नौभ्याम् आगतः इति विग्रहः।
तत्र द्विभ्यां नौभ्याम् इत्यवस्थायां तद्धितार्थोत्तरपदमाहारेण समासः प्रातिसंज्ञा लुक् किमवशिष्यते द्विनौ इति अवशिष्यते द्विनौ इत्यवस्थायां नावौ द्विगोः प्रकृते द्विगुसमासः अस्ति एव कुतः संख्यापूर्वत्वम् अस्ति इति कृत्वा संख्यापूर्वो द्विगुः अतः प्रकृते समासान्तः टच् प्रत्ययः नावो द्विगोः इत्यनेन भवति अतः द्विनौ अ इत्यवस्थायाम् एचो यवायावः इत्यनेन आवादेशः द्विनाव् अ द्विनाव टिलोपस्तु प्रकृते न भवति टिलोपनिमित्ताभावात् अतः द्विनाव् अ द्विनाव इति सिद्ध्यति द्विनाव इति शब्दात् तत्र कथयति हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः एतेन सूत्रेण रूप्य इति प्रत्ययः भवति तस्य द्विगोर्लुग्नपत्येति लुकमाशङ्क्याः नाम द्विगोर्लुग्नपत्येतेन लुक् स्यात् खलु अतः सः लुक् न भवति इत्याशङ्क्याः किमाह द्विगोर्लुग्नपत्ये इत्यत्रेति द्विगोर्लुग्नपत्ये इत्यत्र अचि इत्यस्य अपकर्षणात् हलादेः न लुक् इति द्विगोर्लुग्नपत्ये ततः अग्रे सूत्रमस्ति किम् गोत्रे अलुक् अचि तत्र तस्मात् अचि इति अपकृष्यते क्व द्विगोर्लुक् अनपत्ये इत्यत्र द्विगोः विहितः यः तद्धितसंज्ञकः प्रत्ययः सः प्रत्ययः अनपत्यार्थे विहितः यः प्रत्ययः तस्य लुक् भवति कदा यदि सः प्रत्ययः अजादिः भवति तदा तर्हि प्रकृते रूप्येति शब्दः अस्तु तदा आगतः इत्यस्मिन् अर्थे विहितः अत एव अर्थः क्रियते खलु किं द्वाभ्यां नौभ्याम् आगतः सः प्रत्ययः अनपत्यार्थक एव अस्ति पुनः द्विगोः एव विहितः वर्तते तथापि तस्य लुक् न भवति केन द्विगोर्लुग्नपत्ये इत्यनेन कुतः यतः द्विगोर्लुग्नपत्ये इत्यत्र गोत्रे लुगचि इत्यस्मात् उत्तरसूत्रात् अचि इति अपकृष्यते गतसूत्रे अग्रे विद्यमानात् सूत्रात् पूर्वसूत्रं प्रति कस्यचित् पदस्य स्वीकारः अपकर्षणम् यथा कुगतिप्रादयः उपमतिङ् इत्यत्र उपपदमतिङ् इत्यतः अतिङ् इति अपकृष्टं कुत्र कुगतिप्रादयः अतः तत्र गति शब्द संदर्भे गतिकारकोपपदानाम् इति परिभाषायाः तत्र अस्माभिः परिगणनं कृतं तत्सर्वं चिन्तितं विस्तरेण विचारितं तद्वदत्रापि उत्तरसूत्रात् अचि इति अपकृष्यते तस्य अपकर्षणात् कः अर्थः निरयाति कः अर्थः उद्भवति कस्य द्विगोर्लुग्नपत्ये इत्यस्य नाम द्विगोः तत्र विहितस्य अनपत्यार्थकस्य प्रत्ययस्य तादृशस्य एव लुक् भविष्यति यः अनपत्यार्थकपरकः प्रत्ययः अजादिः वर्तते प्रकृते तु द्विनाव इत्यस्मात् शब्दात् अनपत्यार्थकः तथा आगतः इत्यस्मिन् अर्थे विहितः यः रूप्यप्रत्ययः सः रूप्यप्रत्ययस्तु न अजादिः सः तु हलादिः वर्तते अतः तत् कथयति इत्यत्र अचि इत्यस्य अपकर्षणात् हलादेर्न लुक् अतः प्रकृते रूप्य इति प्रत्ययः यः वर्तते सः हलादिः तस्य आदौ कः हल् र इति रेफः हल् अतः हलादित्वात् न लुक् न भवति इत्यर्थः अतः रूप्य इति तद्वदेव तिष्ठति इत्यर्थः अतः
द्विनावरूप्यः इति सिद्ध्यति। द्वाभ्यां नौभ्याम् आगतः सः द्विनावरूप्यः भवति इत्यर्थः। एवं किल। तत्र उदाहरणान्तरम् इतोपि दीयते। किम्? पञ्चनावः प्रियः इति। कथं विग्रहः? पञ्चनावः प्रियाः यस्य इति विग्रहे उत्तरपदे द्विगुः। उत्तरपदं किं प्रकृते? प्रिया इति। तादृश उत्तरपदे परतः पञ्चन नौ इत्यनयोः समासः भवति। तद्धितार्थोत्तरपदसमाहारे च उत्तरपद, तत्र पठितं खलु, उत्तरपदसमाहारे च पञ्चकवधनः इति स्मर्तव्यम्। अतः प्रकृतेपि पञ्चनौ इत्यस्मात् टच् पूर्वत् आवादेशादिकं विधाय पञ्चनाव इति प्रवर्तते। अतः मेलनेन अतः आहत्य समस्तपदं भवति पञ्चनावप्रियः इति। बहु व्रीहावपि अत्र अन्तः तत्पुरुषसमासः भवति। तादृशात् तत्पुरुषान्तात् टच प्रत्ययः भवति पञ्चनौ इत्यस्मात्। पञ्चकवधनः इत्यत्र स्पष्टता अस्ति चेत् अत्रापि स्पष्टता यै क्लेश एव नास्ति। पुनः उदाहरणं ददाति। किं? द्विनावम् इति। द्वयोः नावोः समाहारः इति विग्रहे द्विगुः केन? तद्धितार्थोत्तरपदसमाहारे च इत्यनेन टच् आवादेशः स नपुंसकम् इति नपुंसकत्वम् समाहारः अस्ति इति कृत्वा नपुंसकत्वं भवति इत्यर्थः। अतः द्विनावम् इति सिद्ध्यति। एवमेव त्रिनावम् इत्यपि सिद्ध्यति। तिसृणां नावां समाहारः इति विग्रहः। अन्यत् कार्यं सर्वमपि द्विनाभवत् इति। तत्र प्रत्युदाह्रियते, प्रत्युदाहरणं दीयते। तत्र उच्यते किं नाम इदमुक्तं खलु। किम्? अतद्धितलुकित्यस्य अनुवर्तनं कृतं खलु। तत् कुतः? मण्डूकपृथुगत्या तस्य अनुवर्तनं एतावत्पर्यन्तं कुतः? तद्विषये कथयति। अतद्धितलुकीति किम्? अतद्धितलुकीति किमर्थमुच्यते इति चेत् पञ्चभिः नौभिः क्रीतः पञ्चनौः इत्येव भवति। कुतः? यतः प्रकृते तद्धितस्य लुक् जातः वर्तते। तद्धितस्य लुक् यत्र न भवति पञ्चनावरूप्य इत्यादिषु तत्रैव समासान्तः टच् विधेयः। प्रकृते तु तद्धितस्य लुक् जातः वर्तते। कथं लुक् जातः वर्तते? तद्द्रष्टव्यम्। तद्धितार्थोत्तरपदसमाहारेण समासः आर्हीयष्ठक् ठक् प्रत्ययः भवति। आर्हादगो पुच्छसङ्ख्या परिमाणा ठक् तेन ठक् भवति। का स्थितिः जायते? पञ्चन इत्यस्य न लोपः पञ्चनौ ठक्। तस्य ठकः अध्यर्थपूर्वद्विगोर्लुगसंज्ञायाम् इत्यनेन लुक् भवति। न तिष्ठति, सः लुकं प्राप्नोति। ठक् च अजादिः। कुतः? तस्य इकादेशः भवति खलु इति। अतः तस्य लुक् भवति। ठकारस्तु तत्र अनुबन्धः, न तु प्रत्ययस्य भागः। तर्हि प्रकृते तद्धितसंज्ञकस्य लुक् जातः वर्तते। अतः तद्धितलुकि सति तु इदं कार्यं न भवति। अतः कृत्वा एव किं कार्यं न भवति? नाम समासान्तः टच् न भवति इति। तत्र द्विनावरूप्यः इत्यत्र रूप्य इत्यस्य तद्धितप्रत्ययस्य लुक् न जातः इति कृत्वा समासान्तः टच्। प्रकृते लुक् जातः इति कृत्वा समासान्तः प्रत्ययः न भवति। अतः पञ्चभिः नौभिः क्रीतः पञ्चनौ इत्येव भवति। पञ्चनावम् इति इत्यादि किमपि न भवति। पञ्चनावः इति न भवति इत्यर्थः। एवञ्च एतावान् विशेषः अस्मिन् सूत्रे वर्तते। ततः
अग्रे यत् सूत्रं वर्तते तत् सूत्रं प्रति वयं प्रविशामः। अग्रे सूत्रम् अस्ति अर्धाच्च इति। अर्धात् पंचमी विभक्तेः एकवचनम्। च इति अव्ययपदम् नावो द्विवोः टच् तत्पुरुषस्य समासान्ताः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वेपि अनुवर्तन्ते। सूत्रार्थः कः कृतः? अर्धान्नावष्टत् स्यात्। कोऽर्थः? नाम अर्धशब्दात्। व्याख्यात्रा सूत्रस्य इतोपि सरलीकरणं क्रियते। सूत्रार्थस्य सरलीकरणं क्रियते। दीक्षितेन उक्तः सूत्रार्थः अर्धान्नावष्टत् स्यात्। नाम अर्धशब्दात् परः यौ नौ शब्दः तदन्तात् तत्पुरुषात् टच् प्रत्ययः भवति इत्यर्थः। अर्धनावम् इत्युदाहरणं साधनीयम्। अर्धन्नपुंसकम् इत्यनेन समासः भवति। अर्धपिप्पली इत्यादि स्मर्येत इति अहं चिन्तयामि। तेन समासः अर्धनम् इति आयाति। ततश्च टच् प्रत्ययः भवति। केन? अर्धाच्च इत्यनेन। आवादेशः अर्धनाव। सु अम् पूर्वरूपम् अर्धनावम् इति रूपं सिद्ध्यति। कथयति अग्रे व्याख्याता अत्र पर्वल्लिङ्गम् द्वन्द्वतत्पुरुषयोः इति स्त्रीत्वम् आशङ्क्याः। भोः, द्वन्द्वसमासः खलु। अतः यथा अर्धपिप्पली इत्यस्मिन् प्रयोगे पर्वल्लिङ्गम् द्वन्द्वतत्पुरुषयोः इति नियमं स्वीकृत्य पिप्पली इति शब्दस्य यल्लिङ्गं तदेव लिङ्गम् अर्धपिप्पली इत्यस्य समग्रस्य पदस्य खलु भवति। तद्वदत्रापि नौ शब्दः स्त्रीलिङ्गे खलु व्यवह्रियते। अतः प्रकृते अपि कथम् उच्यते? अर्धनावम्, अर्धनावा अथवा टित्वात् ङीपः प्रसक्ते अर्धनावी इति खलु वक्तव्यम् स्त्रीलिङ्गे इत्येतत् तत्र कथयति। क्लीबत्वम् च लोकात्। शब्दानां लिङ्गव्यवस्था लोकादपि भवति। समग्रापि व्यवस्था शास्त्रेणैव निर्धार्यते इति नास्ति। अयं शब्दः लोके नपुंसकलिङ्गे एव व्यवह्रियते इति कृत्वा लोकात् प्रकृतिलिङ्गं स्वीकृत्य क्लीबे एव नाम नपुंसकलिङ्गे एव अयं शब्दः व्यवह्रियते। लोकात् नाम संस्कृतलोकात् इत्यर्थः। तत्र अद्यतनभाषान्तरलोकः यः वर्तते सः लोकः न विवक्षितः प्रकृते। संस्कृतलोके क्लीबत्वम् अस्य शब्दस्य व्यवह्रियते इति कृत्वा सः तस्य क्लीबत्वं यथावत् प्रकृते अस्माभिः स्वीक्रियते इत्यर्थः। एवञ्च इदमत्र उदाहरणं भवति। एतावानेव च विशेषः अस्मिन् सूत्रे वर्तते। अग्रेपि टच प्रत्यय विधायकानि सूत्राणि वर्तन्ते। तानि सूत्राणि वयं कार्याः प्राचाम् इत्यादीनि सूत्राणि वयम् अग्रिमे पाठे पठिष्यामः। अद्य तावत् अस्माभिः ग्रामकौटाभ्यां च तक्षणः इत्येकम्, अतेशुनः द्वितीयम्, उपमानादप्राणिषु तृतीयम्, उत्तरमृगपूर्वाच्च सक्थनः इति चतुर्थम्, नावो दिवोः इति पञ्चमम्, अर्धाच्च इति षष्ठम्। आहत्य 6 सूत्राणि पठितानि। अग्रेपि अग्रिमानि सूत्राणि वयम् अग्रिमेषु पाठेषु पठिष्यामः। तत्र श्रोतृभिः भवद्भिः अस्मिन् विषये किञ्चित् अवधानं कर्तव्यम्। नाम पूर्वं सक्थि इत्यत्र यत् समासः उच्यमानः अस्ति केन? व्याख्यात्रा किं पूर्वकालैक सर्वजरपुराणनवकेवलः समानाधिकरणेन सः समासः न युज्यते। यतः पूर्वकालवृत्तिः तत्र पूर्वकालशब्देन विवक्षितः वर्तते। पूर्वकालवृत्तिना उत्तरकालवृत्तिवाचकेन सह समासः भवति। अतएव तत्र सनातानुलिप्तः इत्यादीनि उदाहरणानि अस्माभिः दृष्टानि।
अतः तदिदं परिष्करणीयम् इति मे भाति। अथवा कश्चन विशेषः स्यात् यः मया न ज्ञायमानः स्यात् तद् निस्सङ्कोचं श्रोतृभिः भवद्भिः परामर्शनीयम्। अद्य तर्हि एतावता एव मङ्गलं विधाय वयम् अत्रैव पाठाय विरामं दद्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमस्कारः पुनः। नमो नमः।